इन्द्रो वृद्धश्रवाः स्वस्ति नः भूः विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदशवामरुताः पृश्निमातरः सुभञ्जावानो विदते भुजगमायाः अग्निजिह्वा मानवाः सूरचक्षसो विषयेनो देवा अवशागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वा देवहितं जदायुः शतमेनो शरदो अन्विदेवा जरानश्यकरा जरसन्तनूनां उदराभ्यां नमः सचिव पुरंदराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्राम देवताभ्यो नमः स्थान देवताभ्यो नमः क्षेत्रदेवताभ्यो नमः वासुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सर्वाभ्यो देवीभ्यो नमः एतद्धर्म प्रधान देवताभ्यो नमः भगवते श्री दत्तात्रेये नमः सिद्धि बुद्धि सहिताय श्रीमन्महागणाधिपतये नमः करं संयुज्य भगवान् गणपतिं ध्यायेत सुमुखस्य एकदन्तश्च कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि पूजारम्भे विवाहे च प्रवेशे